तत्राहं सर्वरात्रन्तु विचिन्वज्जनकात्मजां रावणान्तःपुरगतो न चापश्यं सुमध्यमां ततः सीतामपश्यंस्तु रावणस्य निवेशने शोकसागरमासाद्य नपारमुपलक्ष्ये चोचदा च मया दृष्टं प्राकारेण समावृतं काञ्चनेन विकृष्टेन गृहो भावनमुत्तमं सप्रकार अवलुप्य पश्यामि बहुपादमम् अशोकवनिगामध्ये सिंहपापतपोमहान् तमारुह्य च पश्यामि काञ्चनं गदलीवनम् अदूरे सिंहपावृक्षात् पश्यामि वरवर्णिनीं श्यामां कमलभद्राक्षीमुभावस्कृ चनाननां तदेकवाससंवीतां राजोद्वस्तशिरोरुहां शोकसन्तापपीनाङ्गीं सीतां भर्तृहृदे स्थितां राक्षसीभिर्विरूपाभिक्रूराभिरभिसंवृतां मांसशोणितभक्षाभिर्व्याघ्रिभिर्हरिणीमिव सा मया राक्षसी मध्ये दर्शयमाना मुहुर्मुहुः एकवेणीधरादीना भर्तृचिन्ता परायणा भूमिशय्या विवर्णाङ्गी पद्मिनीव हिमागमे रावणात् विनिवृत्तार्ता मर्दव्यकृतनिश्चयः कथञ्चिन् मृगश्चाभाक्षी दूर्णमासादिता मया।